हरि ओम रेचं वाचं प्रपद्ये मनो जजो प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजा मयि सहौजो मयि प्राणापानौ यन्मे छिद्रं चक्षुखो हृदयस्य मनसो वातिगृह्णं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य यस्पतिः भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्र आभुवदूति सदा वृथा सखा कयाश्च चिष्टया वृता कस्त्वा सत्यो मदानां मग्मुहिष्ठो मत्सदन्धसाः दृढाचिदारुजेवसु अभिखुणा सखीनामविता जरित्रेणाम शतं भवास्युतिभिः कया त्वन्न ऊत्या विभ्रमन्दसे वृखन्न कया स्तोत्रेभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुःपदे शन्नो मित्राः शम्भरुणाः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वाताः भवताग्गुशन्नस्तपतु सूर्याः शन्नाः कनिक्रदद्देवाः तर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः शग्गुरात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि धवतामवोभिः शन्न इन्द्रावरुणारातहव्या शन्न इन्द्रा उखणावाजसातौ शमिन्द्रा सोमा सुविताय संजोः शन्नो देवी रविष्ठय आपो भवन्तु पीतये संजोरभिस्रवन्तु नः स्यो न पृथिवीनो
भवान् ऋक्षरानिवेशनी यच्छानाः शर्म सप्रथा आपोहिष्ठामयो भुवस्तान ऊर्जे दधातनो महेरणाय चक्षसे यो वा शिवतमो रसस्तस्य भाजयते हनाः उशतीरिव मातरः तस्मारङ्गमामवो यश्चक्षयाय जिन्वथ आपो जनयथा जना द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि द्रेते दृग्गुहमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्ष्य मित्रस्य चक्षुषा समीक्षामहे देते दृग्गुहमाजोक्ते संदृशिजीव्या संजोक्ते संदृशिजीव्या सम्मो नमस्ते हरसे शोचिखे नमस्ते अस्पर्चिखे अन्यास्ते अस्मत्तपन्तु हेतया पावको अस्मभ्यग्गो शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते भगवन्नस्तु जताः स्वाहा समीहसे यतो जताः समीहसे ततो नो अभयं कुरु शन्नाः कुरु प्रजाभ्यो भयन्नाः पशुभ्यः सुमित्रियान आपोषधया सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टियान् जवयन् विखमाः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदा शतगुं शृणुयाम शरदा शतं प्रब्रवाम शरदा शतमदीना श्याम शरदा शतं भूयश्च शरदा शतात ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः
स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओखलिखोपयो दिव्यान्तरिक्षे पयो पयसवती प्रदिशा सन्तु मह्यम् विष्णोरराटमसि विष्णो स्नप्तेस्थो विष्णो शूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा इसके बना बिंदी अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामा हिग्गुंसीः निवर्तयाम्यायुखेन्नाद्या यप्रजनना यरायस्पोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि
एतानि परासुव यद्भद्रन्तन्न आसुव ॐ सर्वे वा एकवेदानाग्मुरसो यत्साम सर्वे खामे वैनमे तद्वेदानाग्मु रसेनाभिकिञ्चति इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदाशिवः। ॐ श्री सद्गुरुदेव भगवान की जय। लक्ष्मीकान्तेश्वर महादेव की